ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुस्सप्ततितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुस्सप्ततितमे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितम् आण्नद्याः इति। नाम एतत् सूत्रगतः विचारः तत्र यः आसीत् तस्य विचारस्य समापनं गतपाठे अस्माभिः कृतं। वस्तुतस्तु तत्र बहुशयसि शब्दे षष्ठीविभक्तेः बहुवचनम् आदाय अस्माभिः विशेषेण आदौ विचारः कृतः। तत्रोक्तं नद्यन्तात् परत्वान् नुट् बहुशयसि आम् एवं रीत्या तत्र इत्यवस्थायां नुटि सति बहुशयसीनाम् इत्येव प्रयोगः भवतीति तत्र अस्माभिः पठितं। तदनन्तरं सप्तमीविभक्तेः एकवचने विशेषः अस्माभिः पठितः ङेनां नद्यां नीभ्यः इति। तत्र नद्यन्तात् आवन्तात् नीशब्दात् च ङेः आम् स्यात् इति तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। नीस्थाने आम् विहितः, ततश्च आमि परतः ह्रस्व नद्यापो नुड् इत्यनेन सूत्रेण तत्र नुट् स्यात् इति आपत्तिः प्रकटिता। तर्हि तत्र उक्तम् इह परत्वात् आटा नुट् बाध्यते इति उक्तम्। नाम अत्र नुट् न भवति, आडागमः एव भवति। केन? तत्र आणनद्याः इति यद्वर्तते तत् सप्तमाध्यायस्य विषयः भवति। नुड्विधानं तु ततः प्राक्तनं शास्त्रं भवति, अतः प्रकृते नुट् न प्रवर्तते, आडेव प्रवर्तते। आडागमः नुटं प्रबाध्य प्रवर्तते इति। आडागमानन्तरम् अपि नुटः प्रवृत्तिस्तु न भवति। तत्र विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायमादाय अस्माभिः विशेषेण विचारः कृतः। ततः तत्र अस्माभिः शेषम् ई प्रत्ययान्तवातप्रमिवत् तत्र अयं बहुशेयसी शब्दः भवति इति पठितं। सर्वाणि रूपाणि क्रमशः अस्य बहुशेयसी शब्दस्य आरम्भादेव दृष्टानि। ततश्च तत्र अतिलक्ष्मीशब्दविषये विशेषः किञ्चित् दृष्टः। तत्र मूले एव उक्तम् अङ्यन्तत्वान् न सुलोपः इति। अतिलक्ष्मीः इति रूपं तत्र अस्माभिः साधितं। तत्र औणादिक ई प्रत्ययस्य लक्षधातोः विधानम् अस्माभिः लक्षेर्मुट् च इति सूत्रेण दृष्टं। तस्य च मुडागमः अपि अस्माभिः दृष्टः। अतिलक्ष्मी सु तत्र अतिलक्ष्मी इत्यस्मात् सुप्रत्ययः यः तस्य तु सोर्लोपः न भवति इति अस्माभिः तत्र दृष्टम्। समीचीनं। ततः तत्र शेषं बहुशेयसी वत्, नाम अस्य अवशिष्टानि यानि रूपाणि तानि सर्वाणि अपि बहुशेयसी इति शब्दवत् एव
भवन्ति इति च अस्माभिः तत्र दृष्टम्। तदनन्तरं विशिष्टः तत्र शब्दः अस्माभिः ईकारान्तः आरब्धः वर्तते, कुमारी इति। तस्य शब्दस्य विमर्शः अस्माभिः कर्तुम् आरब्धः वर्तते। आदौ तु तत्र मूले उक्तं कुमारीम् इच्छन्, कुमारीव आचरन् वा ब्राह्मणः, कुमारीं यः इच्छति अथवा कुमारी इव यः आचरति सः ब्राह्मणः अथवा अन्योपि क्षत्रियो वा यः कोऽपि वा कुमारी भवति इति। समीचीनं। तत्र नाम कुमारीं यदि ब्राह्मणः एव इच्छति तर्हि सः ब्राह्मणः एव कुमारी इति न। तत्र तु कुमारी शब्दस्य निष्पन्नस्य पुंलिङ्गत्वं स्फोरणाय ब्राह्मणः इति पदं विशेष्यत्वेन, नाम पुंलिङ्गविशेष्यत्वेन स्वीकृतं वर्तते इति भावः। तस्य प्रकारद्वयं व्युत्पत्तेः अस्माभिः तत्र पठितं। तत्र मूले यथा उक्तं क्यजन्तात् आचारकुइबन्तात् वा कर्तरि क्विप्, एवं खलु। तत्र कुमारीम् आत्मनः इच्छति इत्यस्मिन् अर्थे सुप आत्मनः क्यचित्तेन क्यच प्रत्ययः विहितः, क्यचः य अवशिष्यते, सनाद्यन्तादहतवः इत्यनेन तस्य क्यजन्तस्य तत्र धातुसंज्ञा अस्माभिः उक्ता। तत्र क्यजन्तस्य धातुत्वात् तस्य अवयवसुपः अमः सुपो धातुप्रातिपदिकयोः इत्यनेन लुक् भवति, ततः क्विप् च इत्यनेन कर्तरि क्विप् भवति, इकारः तत्र उच्चारणार्थकः भवति, अतो लोपः इत्यनेन तत्र अकारस्य लोपः भवति, अर्थात् यकारोत्तरवर्तिनः अकारस्य लोपः भवति, ततः लोपो वेरुवलि इत्यनेन यकारस्यापि लोपः भवति, वेरुवृक्तस्य इत्यनेन वकारस्यापि लोपः भवति, कुमारी इति रूपं सिद्धं भवति इति मूलशब्दः सिद्धः भवति पुल्लिङ्गे। एवमेव तत्र आचारकुइबन्तादपि अस्माभिः कुमारी शब्दः साधितः। तत्र कुमारी इव आचरति इत्यस्मिन् अर्थे अग्रिमप्रकरणेषु वार्तिकं पठिष्यते, सर्वप्रातिपदिकेभ्यः कुइब्वा वक्तव्यः इति। एतेन तत्र क्विप् क्रियते, तत्र कपौ इतौ भवतः, नाम तस्य इतसंज्ञा भवति, वेरप्रक्तस्य इत्यनेन वलोपः भवति, कुमारी इत्येव अवशिष्यते, सनाद्यन्तादहतवः इत्यनेन तस्य धातुसंज्ञा भवति, ततः धातुत्वात् कर्तरि क्विप् प्रत्ययः भवति, क्विप् च इति कृदन्तस्थेन सूत्रेण, कृतप्रकरणे पठितेन सूत्रेण। सम्यक्। तस्य क्विपः अपि सर्वलोपः भवति, कुमारी इति रूपम् आचार कुइबन्तपक्षे अपि लभ्यते। नाम इति कुमारी इति मूलशब्दः, निष्पन्नं रूपम् इति न, मूलशब्दः आचारकुइबन्तपक्षे अपि अत्र प्राप्तः भवति। एवं खलु। तत्र एतावानेव विषयः अस्माभिः गतपाठे पठितः वर्तते। तत्र व्याख्यायाः अन्तिमा पङ्क्तिः इत्थमासीत्। लघुलघुपङ्क्तयः गतपाठस्य अन्ते व्याख्यायाः लघुलघुपङ्क्तयः इत्थम् आसन्। सनाद्यन्ताः इति धातुत्वात् कर्तृक्विप्, तस्य च पूर्ववत् कृत्सनलोपः कुमारीति रूपम् इति अस्माभिः पठितम्। इतः अग्रे अस्माभिः पठनीयं वर्तते। अयञ्च अस्माकं क्रमे तत्र चतुस्सप्ततितमः पाठः गतपाठः सम्पन्नः। अधुना तावत् प्रकरणस्यास्य पञ्चसप्ततितमः पाठः आरब्धः भवति। तत्र अग्रे कथयति व्याख्याता, नाम तदेव कुमारी इति आचारकुइबन्तपक्षे यद्रूपम् अस्माभिः साधितं तस्य सिद्धेः अनन्तरं कथयन्नस्ति। न च क्विबर्थं प्रति कुमारी शब्दस्य उपसर्जनत्वात् गोस्त्रियोः इति ह्रस्वः शङ्क्यः। एवं किल।
क्विबर्थः यः वर्तते, क्विब् कस्मिन् अर्थे विहितः? कर्तृर्थे विहितः। कर्ता अत्र कुमारी इव यः आचरन् वर्तते सः कर्ता। सम्यक्, तस्मिन् अर्थे अत्र क्विब् प्रत्ययः विहितः वर्तते। समीचीनं। तत्र कथयन्नस्ति, न च क्विबर्थं प्रति कुमारी शब्दस्य उपसर्जनत्वात्, नाम कुमारी इति योऽयं शब्दः तस्य उपसर्जनत्वात् गोस्त्रियोः इति, नाम तस्य गोस्त्रियोरुपसर्जनस्य इति सूत्रम् अग्रे अस्माभिः पठिष्यते। तेन सूत्रेण ह्रस्वः शङ्क्यः, नाम न शङ्क्यः इति उच्यमानं वर्तते। ह्रस्वः स्यात् इति पूर्वपक्षिणा अत्र आक्षिप्तं वर्तते। कथयति, कुतः न शङ्क्यः? तत्र अग्रे कथयन्नस्ति, गोस्त्रियोः इत्यत्र शास्त्रीयोपसर्जनस्य एव ग्रहणात्। गोस्त्रियोरुपसर्जनस्य इत्यत्र शास्त्रीयं यद् उपसर्जनं भवति तस्य एव ग्रहणं क्रियते। एवं खलु? कथयति, कृत्रिमाकृत्रिमयोः कृत्रिमस्यैव ग्रहणात् इति। कृत्रिमाकृत्रिमयोः कृत्रिमस्यैव ग्रहणं भवति, अकृत्रिमस्य ग्रहणं न भवति इति भावः। एवं खलु? वानवः, नाम अत्र यद् उपसर्जनत्वं विहितं वर्तते तत् शास्त्रेण सम्पन्नं न वर्तते। वानवः, तस्य शास्त्रेण अत्र सिद्धिः न जाता वर्तते। कृत्रिमत्वं नास्ति, अकृत्रिमत्वम् अस्य उपसर्जनस्य वर्तते। अतः कृत्रिमाकृत्रिमयोः कृत्रिमस्यैव ग्रहणम् अत्र भविष्यति। उपसर्जनत्वं यदि कर्तव्यं, प्रकृते च कुमारीशब्दस्य क्विबर्थं प्रति यद् उपसर्जनत्वं तन्न शास्त्रीयम्, अर्थात् शास्त्रीयं कृत्रिमं नास्ति। शास्त्रीयं नाम कृत्रिमं नास्ति, तत्तु अकृत्रिमं वर्तते। अतः उपसर्जनत्वं नाम उपसर्जनह्रस्वत्वं यदि गोस्त्रियोरुपसर्जनस्य इत्यनेन वक्तव्यं तर्हि कृत्रिमत्वमेव प्रकृते अस्य नाम कृत्रिमत्वात् प्रकृते कुमारी इत्यस्य ह्रस्वत्वं न भवति इति भावः। अकृत्रिमत्वात्, कृत्रिमत्वं नास्ति, अतः कृत्रिमम्। सम्यक्। तदिदं वयं यथा अग्रे अग्रे उपसर्जनविषये वयं किञ्चित् पूर्वमपि श्रुतवन्तः स्मः। अग्रे अग्रे यथा वयं गोस्त्रियोरुपसर्जनस्य इत्यादिविधानं समासेषु पठिष्यामः तत्रापि विषयः स्फुटतां यास्यति। मूले अनुक्तोऽपि विषयः कश्चन पठिष्यमाणविषयाणां तत्र पूर्वसंस्कारार्थं भवतु इति एतदर्थं प्रकृते उक्तं वर्तते। व्याख्याता उक्तः अयं विषयः। समीचीनम्। अस्तु, अग्रे कथयति, हल्ङ्याबिति सुलोप इति। मूले पश्यन्तु, हल्ङ्याप् इति सुलोपः, नाम हल्ङ्याभ्यो दीर्घात् सुदिस्य वृत्तं हल् इत्यनेन कुमारी इति शब्दः यः अस्ति, यः च अस्माभिः तत्र कुमारीम् इच्छति इत्यस्मिन् अर्थे क्यचा अपि च आचारक्विपा द्विधा च यः शब्दः साधितः तस्मात् सुप्रत्ययः भवति, तस्य हल्ङ्याभ्यो दीर्घात् सुदिस्य प्रयुक्तं हल् इत्यनेन सोर्लोपः प्रथमाविभक्तेः एकवचने भवति। कुमारी इत्येव तत्र रूपं भवति प्रथमाविभक्तेः एकवचने पुल्लिङ्गे। यथा स्त्रीलिङ्गे भवति तद्वत् अत्रापि भवति इति भावः। कथयति, न च क्यजन्ते कथं सोर्लोपः। क्यच प्रत्ययान्ततया अपि अस्माभिः कुमारी इति शब्दः साधितः खलु। अतः क्यच प्रत्ययान्ततया प्रकृते कथं वा सोः लोपः, कुतः? कथयति, पूर्वस्मात् विधौ अल्लोपस्य स्थाने उद्भावादिति वाच्यम्।
तत्र अतो लोपः भवन्तः सर्वामपि प्रक्रियां पूर्वं श्रुतवन्तः क्यजन्तपक्षे। अतो लोपः इत्यनेन क्यचः यः या इति वर्तते तत्र यकारोत्तरवर्तिनः अकारस्य लोपः अतो लोपः इत्यनेन क्रियते। तदनन्तरं यकारस्य लोपं कुर्मः, एवं खलु। स च लोपः अलोपः आर्धधातुके परतः एव भवति। परतः क्विप् यः विहितः भवति आर्धधातुकसंज्ञकः सः तत्र कारणं भवति, एवं खलु। अतः तदेव उक्तं पूर्वस्मात् विधौ अल्लोपस्य स्थानिवद्भावादिति वाच्यम् इति। एवं किल तत्र परनिमित्तः अजादेशः स्थानिवत् स्यात्, स्थानिभूतात् अजः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति एकः सूत्रार्थः। कस्य? अचः परस्मिन् पूर्वविधौ इत्यस्य। अपरत्र पूर्वस्मात् परस्य परत्वेन दृष्टस्य विधौ कर्तव्ये इत्यपि अपरः सूत्रार्थः भवति। नाम सोऽपि कश्चन पक्षः भाष्ये उपस्थापितः भवति इति अल्लोपोनः इति सूत्रपठनवेलायां युष्णः इति रूपसिद्धीकरणवेलायाम् अस्माभिः अयं विचारः तत्र श्रुतः पठितः। मूले एव अयं विचारः आगतः आसीत्, भवन्तः स्मरेयुः। तर्हि तत्र उच्यते पूर्वस्मात् विधौ अल्लोपस्य स्थानिवद्भावात् किन्न वाच्यं नाम क्यजन्ते कथं सोर्लोपः, नाम क्यजन्ते सति तत्र सोर्लोपः कथम्, एवं किल। तत्र स्थानिवद्भावात् अकारः खलु लब्धः भवति, अन्ते ङी न लभ्यते कुमारी इत्यस्य, यस्मात् परतः विद्यमानस्य सोर्लोपः स्यात् इति आपत्तिः प्रकट्यमाना वर्तते। स्थानिवद्भावेन लुप्तः यः अकारः सः लभ्यते, सः आदेशः लोपादेशः यः जातः वर्तते सः अवत् भवति। अतः अकारव्यवधानेन सोर्लोपः न भवति इति शङ्क्यते पूर्वपक्षिणा। तथा न वाच्यं। कुतः न वाच्यं? तदर्थं कथयति अग्रे क्वौ लुप्तन्न स्थानिवत् इति। क्वौ परतः यद् लुप्तं भवति, अर्थात् क्विप् प्रत्यये परतः यद् लुप्तं भवति तत् स्थानिवद्भावं न प्राप्नोति इति पठिष्यते अग्रे। तस्य सः आदेशः स्थानिवद्भावं न प्राप्नोति इति भावः। अतः एतेन वचनेन प्रकृते स्थानिवद्भावः भवति, तत्र स्थानिवद्भावः यः प्राप्यमाणः भवति पूर्वस्मादपि विधौ परस्य दृष्टत्वेन विधौ कर्तव्ये इति पक्षान्तरम् आदाय इति न शङ्कनीयं, यतः निषेधः उक्तः वर्तते क्वौ लुप्तं न स्थानिवत् इति। सम्यक्। तर्हि कोऽर्थः? यत् प्रथमपुरुषस्य एकवचने तत्र कुमारी इत्यस्मात् शब्दात् यः सुप्रत्ययः उत्पन्नः भवति सः सुप्रत्ययः तत्र नाम लोपं प्राप्नोति एव। प्रथमलिङ्गग्रहणं च इति अस्माभिः प्रथमस्य लिङ्गस्य ग्रहणं क्रियते इति उच्यते किल। अतः तत्र कृत् प्रत्ययशक्त्या क्विपा यदि कुमारीशब्दः इदानीं पुल्लिङ्गं प्राप्तवान् अस्ति चेदपि विग्रहवेलायां तस्य यत् स्त्रीलिङ्गमासीत् तदेव आदाय अत्र ङन्तत्वं स्वीक्रियते, ङन्तत्वाच्च सोर्लोपः भवति इति भावः। तर्हि प्रथमपुरुषस्य एकवचनस्य रूपाणि एतावता अस्माभिः अत्र साधितानि वर्तन्ते। समीचीनम्। इदानीं तत्र अग्रे कथयति व्याख्याता कुमारी औ इति स्थिते। कुमारी औ इत्यवस्थायाम् इको यणचि इति यणपवादम् इयमाशङ्कितुम् आह इति।
तत्र इको यणचित्यस्य अपवादः वर्तते. कः? अचिष्णुधातु भ्रुवाङ् योर्यङ् इति तत्सूत्रं प्रकृते प्रवर्तेत. वस्तुतः इको यणचि इत्यनेन सूत्र इति यः यणादेशः, तस्य यणादेशस्य एव अयम् अपवादः भवति. षष्ठः अयम् अपि अपवादः, अर्थात् षष्ठाध्यायस्थः अयम् अपवादः. समीचीनम्. कथयति कुमारी औ इति स्थिते इको यणचि इति यणापवादम् इयङमाशङ्कितुमाह. यणः अपवादः यः वर्तते, इयङादेशः, सः स्यात्. यदि कुमारी औ इत्यत्र ईकारस्य स्थाने इयङादेशः स्यात्, इयङः ईय् इति अवशिष्यते, सः आदेशः यदि स्यात् तर्हि कुमार् इय औ कुमार्यौ इति रूपं स्यात्, सुधियौ इतिवत्. किं? कुमार्यौ इति स्यात्. परन्तु रूपं किम् अपेक्षितम् अस्ति? रूपं तु अपेक्षितम् अस्ति कुमार्यौ. पुल्लिङ्गे अपि कुमार्यौ इत्येव रूपं तत्र अपेक्षितं वर्तते. सम्यक्. तर्हि किम् इदं सूत्रम् आरभ्यमाणमस्ति इति चेत् मूले एव भवन्तः द्रष्टुं शक्नुवन्ति. सूत्रं वर्तते अचिष्णुधातु भ्रुवाङ् योर्यङ् इत्यस्ति सूत्रम्. तत्र सूत्रस्य पदच्छेदः आदौ अस्माभिः द्रष्टव्यः. सूत्रे अचि इति सप्तम्यन्तं पदं भवति. अच् इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं पदं भवति. ततः श्नुधातु भ्रुवाम् इति तत्र सप्तमी विभक्तेः, क्षन्तव्य, षष्ठी विभक्तेः बहुवचनान्तम् इदं पदं भवति. युवोः इति षष्ठ्यन्तं पदं भवति. ञौ इति प्रथमान्तं पदं भवति. समीचीनं. तत्र विग्रहं कथयन्नस्ति. आदौ युवोः इत्यस्य विग्रहं कथयन्नस्ति व्याख्याता. तत्र पश्यन्तु. कथयति इश्च उश्च यू इतरेतर योगद्वन्द्वः अत्र भवति. क्व? इश्च उश्च यू. सम्यक्. अग्रे उच्यते तयोः युवोः इति. सम्यक्. इतोपि स्पष्टीकुर्वन् अस्ति इवर्णो वर्णयोः इति. षष्ठीविभक्तेः द्विवचनम् उक्तमेव युवोः इत्यत्र. अर्थात् इकारः यः वर्तते, उकारश्च यः वर्तते, तयोः इति अर्थः लब्धः भवति. इदानीं युवोः इत्यत्र इतरेतरयोगद्वन्द्वसमासो भवति. इदानीम् अग्रिमपदस्य विग्रहं कुर्वन् अस्ति. अग्रिमं पदं किं? श्नुधातु भ्रुवाम् इति. तत्र श्नुश्च धातुश्च भ्रूश्च इति द्वन्द्वः इति विग्रहं कुर्वन् अस्ति. श्नुश्च धातुश्च भ्रूश्च. श्नुधातु भ्रुवः तेषां श्नुधातु भ्रुवाम् इदं षष्ठीविभक्ते बहुवचनान्तं भवति. पदेऽस्मिन् अपि तत्र सप्तमी नैव इतरेतरयोगद्वन्द्वः भवति. सम्यक्. अग्रे कथयति विभक्तिस्तु षष्ठी अस्ति. अचिनुधातु भ्रुवाम् इति उक्तमेव. अग्रे कथयति प्रत्ययग्रहणपरिभाषया श्नुप्रत्ययान्तं विवक्षितम् इति. श्नु इति प्रत्ययः गृहीतः वर्तते. कीदृशः प्रत्ययः? विकरणप्रत्ययः अस्ति सः. अतः प्रत्ययग्रहणे यस्मात् सः विहितः तदादेस्तदन्तस्य ग्रहणम्, अर्थात् प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति तत्र पक्षमादाय तदन्तग्रहणं क्रियते. समीचीनम्. अपि च श्नुप्रत्ययः, श्नु इति विकरणप्रत्ययः स्वादि
गणे अग्रे अस्माभिः पठिष्यते। स्वादिभ्यश्नुः इत्यत्र अग्रे कथयति योरिति धातोरेव विशेषणम् इति। योः इति यदुच्यते तद्धातोः एव विशेषणं वर्तते, अतः तदन्तविधिः भवति। अग्रे कथयति श्नुभ्रुवोस्तु नित्यम् उवर्णान्तत्वात् न तद्विशेषणम् इति। श्नुप्रत्ययः यः अस्ति सः उकारान्तः एव भवति। भ्रू यः धातुः वर्तते सः अपि उकारान्तः एव भवति। अतः कथयति नित्यम् उवर्णान्तत्वात् न तद्विशेषणम् इति। एवं खलु योः इति यदुक्तं वर्तते तद् धातोः विशेषणं भवति। श्नु अपि च भ्रू इत्यनयोः विशेषणं प्रकृते नास्ति इति उच्यमानं वर्तते। धातुः इति विशेषणं नास्ति। विशेषः सूत्रार्थकथनवेलायाम् इतोपि स्फुटः भविष्यति। सूत्रार्थः कथम् अत्र संजातः वर्तते इति व्याख्याता कथयन्नस्ति तावदेव। अग्रे कथयति इवर्णान्तत्वं तु असम्भवात् न तद् विशेषणं नाम इवर्णान्तत्वं श्नु अपि च भ्रू इत्यस्य विशेषणत्वं न प्राप्नोति इति। कुतः कथयति सम्भवव्यभिचाराभ्यां स्याद् विशेषणम् अर्थवत् इति न्यायात्। सम्भवव्यभिचाराभ्यां सम्भवः स्यात् अथवा व्यभिचारः स्यात् इति एताभ्याम् एव विशेषणं यद्भवति तद् अर्थवत् भवति, नाम तस्य विशेषणस्य सङ्गतिः भवति इति। सम्भवः अपेक्षितः, व्यभिचारो वा अपेक्षितः इति। व्यभिचारः प्रायः व्यावर्तकत्वमत्र विवक्षितं स्यात्। न्यायशैल्या व्यभिचारशब्दस्य अत्र सङ्गतिः कर्तव्या स्यात्, परन्तु सम्भवविषये तु अत्र कथयितुं शक्यते मया। नाम श्नु अपि च भ्रू इति अनयोः उकारान्तत्वमेव न क्षन्तव्यः, इकारान्तत्वमेव नास्ति खलु, अतः तस्य इवर्णान्तत्वमिति विशेषणमपि भवितुं नार्हति। अङ्गस्य इत्यधिकृतम्, अङ्गस्य इत्यस्मिन् अधिकारे इदं सूत्रं पठितं भवति। षष्ठाध्यायस्य चतुर्थः पादः अयं वर्तते। तत्रापि सप्ततम् इदं सूत्रं वर्तते। अङ्गस्य इति सूत्रं तु तावत् चतुर्थपादस्य प्रथममेव सूत्रं भवति षष्ठाध्याये। चतुर्थपादस्य सत्यं प्रथमस्य न चतुर्थस्य। अस्तु, कथयति ततश्च प्रत्यये परे इति लभ्यते। अङ्गं यदि लब्धं तर्हि अङ्गात् अङ्गं तदा एव भवति यदा तस्मात् कस्यचित् प्रत्ययस्य विधानं क्रियमाणं भवति, अथवा यस्मात् प्रत्ययः विधीयते तस्य अङ्गत्वं भवति। एवं खलु। अग्रे उक्तम् अचीति तद्विशेषणम्। अचि इति यद्वर्तते तत् तस्य विशेषणं वर्तते। सम्यक्। तदादिविधिः इति, अतः तत्र तदादिविधिर्भवति। तदाह ततः कथयति किं श्नुप्रत्ययान्तस्य इत्यादिना सूत्रार्थं पश्यन्तु। अचिष्णुधातुर्वाङ् योरिवङो इत्येतस्य एतावता अस्माभिः पदच्छेदः दृष्टः किं किम् अनुवर्तते, किं कस्य विशेषणं, क्व तदन्तविधिः भवति इत्यादिकं सर्वं विचारितम्। अधुना सूत्रार्थं पश्यन्तु। श्नुप्रत्ययान्तस्य, श्नु इति यः प्रत्ययः वर्तते तदन्तस्य इवर्णो वर्णान्तस्य धातोः प्रथमः विषयः कः अस्ति अत्र? श्नुप्रत्ययान्तं शब्दस्वरूपं किमपि अस्ति यदि तस्य। द्वितीयः विषयः इवर्णो वर्णान्तस्य, नाम इकारः यस्य अन्ते वर्तते अथवा उकारः यस्य अन्ते वर्तते तादृशस्य, कस्य धातोः इति। श्नुप्रत्ययान्तस्य इवर्णो वर्णान्तस्य धातोः तृतीयः विषयः उक्तः। भ्रू इत्यस्य च अङ्गस्य,
नाम भ्रू इति च यत् अङ्गं वर्तते, भ्रू इत्यस्य च अङ्गस्य खलु, नाम एतादृशं त्रिविधम् अङ्गम् अपेक्षितं भवति। श्नुप्रत्ययान्तम् अङ्गम्, इवर्णधातुरूपम् अङ्गम् अथवा उवर्णधातुरूपम् अङ्गम्, अथवा भ्रू इति यद् ऊकारान्तम् अङ्गं वर्तते तादृशस्य अङ्गस्य इयङु अङौ नाम इयङु अङौ स्तः अजादौ प्रत्यये परतः। नाम इकारान्ताः धातवः यत्र भविष्यन्ति तेषां तु अजादिः तेभ्यस्तु अजादिप्रत्ययः परतः यदि भवति तर्हि तेषाम् इकारान्तानां धातूनां स्थाने तत्र इयङादेशः भविष्यति स्थानसाम्यात्। श्नुप्रत्ययान्तः उकारान्तः वर्तते, अन्ये च उकारान्ताः ये धातवः सन्ति, किञ्च भ्रू इति अन्यः यः शब्दः वर्तते सः अपि ऊकारान्तः वर्तते। अतः उकारान्तानां तु स्थाने उवङादेश एव तत्र भवति। सम्यक् इयङ् ङित् वर्तते, उवङ अपि ङित् भवति, अतः ङिच्च इत्यनया परिभाषया अन्त्यस्य एव एतौ आदेशौ भवतः इत्यपि अस्माभिः तत्र स्मर्तव्यं। तच्च अग्रे वक्ष्यते अपि। समीचीनं। ततः कथयति सूत्रार्थः ज्ञातः। इदानीं किञ्चन दलप्रयोजनम् आदौ कथयन्नस्ति व्याख्याता। किं कथयति पश्यन्तु। युवोः किं चक्रतुः इति, नाम इवर्णान्तस्य ऊवर्णान्तस्य एव धातोः इयङादेशः उवङादेशो वा क्रमशः भवति। चक्रतुः इत्यत्र तु डुक्रियकरणे इत्यत्र कृ नाम इति कृ इति धातुः भवति। सः न तु इकारान्तः वर्तते न च उकारान्तः वर्तते। अतः प्रकृते चक्रतुः इत्यत्र चक्र अतुस् इत्यवस्थायां चक्र इत्यत्र ऋवर्णः यः वर्तते तस्य स्थाने इयङ् अथवा उवङ् न भवति इति भावः। यदि युवोः इति नोच्येत तर्हि यस्य कस्यापि तत्र यत्किमन्तस्यापि धातोः तत्र इयङ् वा उवङ् वा प्राप्नोति स्म आदेशः, तेन अनिष्टं रूपं भवति स्म। इष्टं तु चक्रतुः इत्येव वर्तते इति भावः। अतः चक्रतुः इत्यत्रापि इयङ् उवौ न स्याताम् इत्येतदर्थं तत्र युवोः इति उक्तं सूत्रे। ततः पृच्छति अचि इति किम्? नाम अचि इति कुतः उच्यते? नाम अचपरकत्वम् अपेक्षितमेव। कथयति आप्नुयात्। आप्नुयात् इत्यत्र आप्लु व्याप्तौ इति धातुः वर्तते। आप्लु व्याप्तौ इति मध्ये नु इति दृश्यते खलु आप्नुयात् इत्यत्र। सः श्नु वर्तते विकरणप्रत्ययः, तस्य नु इति अवशिष्यते, शकारस्य इतसंज्ञा भवति। अतः आप् नु यात् इत्यत्र नु एतदनन्तरम् अच् नास्ति। कः अस्ति? यासुटः यकारः वर्तते, सः तु अच् न भवति, सः तु हल् वर्तते। अतः अत्र उवङादेशः न भवति। यदि अचि इति नोच्येत तर्हि प्रकृते अपि उवङादेशः भवति स्म। आप्नुव्यात् आप्नुव्यात् इति अनिष्टं रूपं भवति स्म। एवं खलु। तत्र आप्नुव्यात् इत्यवस्थायामपि वकारस्य लोपः लोपोयोर्वल् इत्यनेन वक्तुं न शक्यते। कुतः? यतः परतः वल् प्रत्याहारस्थः वर्णः नास्ति। यकारः वल् प्रत्याहारे नान्तर्भवति। अतः सम्यक् इति दलप्रयोजनद्वयम् उक्तम्।
अग्रे किं कथयन्नस्ति व्याख्याता इत्यपि पश्यामः। कथयति इयम् उवङ् इत्यनयोः अनेकाल्त्वात् इयादेशः यः वर्तते उङादेशश्च यः वर्तते इत्यनयोः उभयोः अपि अनेकाल्त्वं वर्तते। इयङ् इत्यस्य इ य इति अवशिष्यते। अकारः उच्चारणार्थकः, ङकारः इति संज्ञकः। उवङ् इत्यत्रापि उ उव इत्येव अवशिष्यते। तत्र अकारः उच्चारणार्थकः, ङकारः इति संज्ञां लभते। सम्यक्। तत्र कथयति इयङ् उङ् इत्यनयोः अनेकाल्त्वात्, अनेकाल्त्वं वर्तते कृत्वा सर्वादेशत्वम् आशङ्क्याः, नाम तस्य सर्वादेशत्वम् आशङ्क्य कथयति। किं ङिच्च इत्यन्तादेश इति मूले पश्यन्तु। ङिच्च इत्यन्तादेशः अयमप्यन्त्यस्य एव स्यात् इति परिभाषाप्रकरणे अस्माभिः ङिच्च इत्यस्य समग्रं विवरणं पठितं खलु। सम्यक्। कथयति न च श्नुधातु भ्रुवामिवर्णो वर्णयोः इत्येवं व्याख्यायताम्। एवं खलु। नाम सूत्रं किं वर्तते? अचश्नुधातुर्वाङ्योर्योः इति खलु सूत्रं वर्तते। तस्य व्याख्या मूले ग्रन्थे कथं कृता वर्तते? श्नुप्रत्ययान्तस्य इवर्णो वर्णान्तस्य धातोः भ्रू इत्यस्य च अङ्गस्य इमो स्तः अजातुप्रत्ययपरतः इति खलु। एवं एतादृशं व्याख्यानं परित्यज्य तत्र श्नुधातु भ्रुवाम् इवर्णो वर्णयोः, एवं खलु। श्नु धातु भ्रुवः ये वर्तन्ते तेषां तत्र तथा यथा यथा लभ्यमानाः सन्ति इवर्णाः अथवा उवर्णाः, तेषाम् अथवा यः लभ्यमानः अस्ति, यत्र यत्र इवर्णः यत्र यत्र उवर्णः लभ्यमानः वर्तते तस्य स्थाने अथवा तयोः इवर्णो वर्णयोः इत्येवं व्याख्यायतां। नाम एवं रीत्या एव सूत्रस्य व्याख्या भवतु इति न वक्तव्यं। कुतः? कथयति ङित्वं च न क्रियतामिति वाच्यम्, अपि च ङित्वं न क्रियताम्। एवं रीत्या व्याख्याय इयङ् वङ् इत्यत्र ङित्वं न क्रियताम्। कथयति एवं सति यदि एवं क्रियेत तर्हि क्षिपति इत्यादौ अतिव्याप्तेः इति। नाम क्षिपति इत्यादिषु प्रयोगेषु तत्र अतिव्याप्तिः भविष्यति। श्नुधातु भ्रुवाम् इवर्णो वर्णयोः इति। तर्हि तत्र क्षिपति इत्यत्र धातुः अस्ति क्षिप, तत्र इवर्णस्तु अस्ति एव खलु। क्ष इ पु, एवं खलु। तत्र च ङित्वं न कृतं यदि तर्हि तस्य क्षिप् इत्यत्र यः इकारः वर्तते तस्य इकारस्य इयङादेशः स्यात् यदि एवं रीत्या व्याख्यानं कृतं। कथं? श्नुधातु भ्रुवाम् इवर्णो वर्णयोः, तर्हि क्षीयपत् इति किमपि अनिष्टं रूपं स्यात्। तत्र अतिव्याप्तिः स्यात्। अनपेक्षितस्थले अपि क्षिप इत्यत्र यः इकारः अस्ति तत्रापि इयङादेशः स्यात्। तर्हि भवतां शङ्का स्यात्, किं भोः क्षिप इत्यत्र तथापि कुतः इकारस्य इयङादेशः कर्तुं शक्यते? परतः तु पकाररूपः हल् वर्तते। तत् सूत्राय तु अच् इति व्यञ्जनं परतः अपेक्षितं। तद् एषा शङ्का या भवतां मनसि आगता वर्तते तत्रैव व्याख्याता पुनः कथयन्नस्ति पूर्वपक्षमादाय। न च अजादिप्रत्ययपरतः इत्यनेन तन्निरासशङ्क्यः। अचि अस्ति खलु सूत्रे, अतः अजादिप्रत्यये परतः क्षिप इत्यत्र इकारात् परतः अजादिप्रत्ययः नास्ति इति कृत्वा इकारस्य इङादेशः न भविष्यति इति इङादेशस्य निरासः नाम निवृत्तिः भविष्यति इत्येवं न शङ्क्यं। तन्निरासः शङ्क्यः न शङ्क्यः। कुतः? अङ्गाक्षिप्तप्रत्ययपरकत्वस्य नाम अङ्गस्य इति आगच्छति खलु,
तेन अङ्गस्य इत्यनेन आक्षिप्यते किं प्रत्ययः, यतः प्रत्ययः अङ्गात् परतः एव भवति। कथयति अङ्गाक्षिप्तप्रत्ययपरकत्वस्य अङ्गविशेषणतया एव उचितत्वात् इत्यलम्, एव उचितत्वात् इत्यलम् एवं नाम तत्र अङ्गस्य इति आगच्छत्येव खलु, तदर्थं प्रत्ययपरकत्वम् अपेक्षितं तावदेव। अङ्गं किं क्षिप, तस्मात् परतः यः कोऽपि प्रत्ययः कर्तव्यः खलु, वा न वा? स च प्रत्ययः तत्र अस्ति कः, क्षिपति इत्यत्र शप् मध्ये अरूपेण यः श्रूयमाणः वर्तते, स च अजातिः अस्ति। अङ्गं किम् अस्ति, क्षिप् अस्ति, एवं खलु। अङ्गे धातुः यः वर्तते, अङ्गभूतं यः धातुः वर्तते तस्मिन् इकारः अपेक्षितः तावदेव। तस्मात् अङ्गात् परतः अजादिप्रत्ययः अपेक्षितः, इकारात् परतः अजादिप्रत्ययः अपेक्षितः इति न उच्यते, वा न वा? अङ्गे यः इकारः वर्तते अथवा इकारयुक्तं यदङ्गं वर्तते तस्मात् अङ्गात् परतः अजादिप्रत्ययः अविवक्षितः अपेक्षितः, तच्च अत्र अस्ति। क्षिप इत्यस्मात् अङ्गात् परतः अ इति प्रत्ययः अस्ति खलु, क्षिप अति क्षिपति, एवं खलु। अतः प्रकृते इयङादेशः स्यात्। सम्यक्। तर्हि किं कर्तव्यं, तर्हि एवं व्याख्यातव्यं, किं श्नुप्रत्ययान्तस्य इवर्णो वर्णान्तस्य धातोः, क्षिपिति इवर्णान्तः धातुः अस्ति वा, न खलु, अङ्गं स्यान्नाम इवर्णान्तधातुर्नास्ति। अतः अत्र इकारस्य इयादेशोऽपि भवितुं नार्हति इति भावः। समीचीनम्। इति यद्यपि मूले नोक्तं तथापि अस्मद्बोधाय व्याख्यात्रा अयं विचारः अत्र उपस्थापितः। समीचीनम्। ततः कथयति अग्रे, मूले व्याख्याता इङ्गितं कुर्वन् अस्ति, आन्तरतम्यादिति, एवं किल। तत्र मूले पश्यन् चेत् ज्ञायते, आन्तरतम्यादेर्यङ् अर्थात् आन्तरतम्यात् एः इयङ् इति भावः। सम्यक्। तत्र कथयति तालुस्थानकस्य इवर्णस्य तादृश एव इयङ् इति भावः। नाम आन्तरतम्यं कथं, स्थानेन्तरतमः, स्थानसाम्यं खलु स्वीकुर्मः, प्रयत्नसाम्यम् अपि स्वीकुर्मः। अतः अत्र इवर्णश्चेदन्ते तस्य स्थाने इयङ् एव भवति, स्थानसाम्यात्, तालुस्थानसाम्यात् इति भावः। अग्रे कथयति ओरुवङ्, ओः स्थाने तु उवङ् भवति, तदेव व्याख्याता तस्य व्याख्यानम् अग्रे कुर्वन् अस्ति। ओष्ठस्थानकस्य उवर्णस्य तादृशः एव उवङ् इत्यर्थः, एवं खलु। ओष्ठस्थानकः यः उवर्णः वर्तते सः अन्ते यदि कस्यचित् अथवा श्नु वा भ्रू वा अथवा तादृशः धातुः यस्य अन्ते उकारः वर्तते तस्य उवङ् एव भवति, अन्यः ईवर्णः भवितुं नार्हति स्थानसाम्याभावात्। स्थानसाम्यं तत्र उ इत्यनेन सह एव भवति। समीचीनम्। इति अग्रे बहूषु प्रकरणेषु अपेक्षितस्य सूत्रस्य प्रकृते कुमारी औ इत्यवस्थायां सम्प्राप्तिव्याजेन बोधः अस्माकं कृते ग्रन्थकारेण कारितः। समीचीनम्। कथयति अग्रे, इतीयङि प्राप्ते इति मूले पश्यन्तु। इति इयङि प्राप्ते नाम कुमारी औ इत्यवस्थायां यः इ इति वर्तते तस्य इ इत्यस्य स्थाने इयङादेशः सम्प्राप्तः भवति। अपि च वयं प्रकृते अचिष्णुधातुभ्रुवाम् इत्यस्य
उदाहरणं तत्तत् प्रकरणे अग्रे ज्ञास्यामः, पठिष्यामः। तत्र सामान्येन कानि कानि उदाहरणानि भवन्ति तानि संक्षेपेण अत्र वदामि। व्याख्यात्रा नोक्तं वर्तते, परन्तु भवतां किञ्चित् तत्र संस्कारार्थम् सूत्रस्य चिरसंस्कारार्थं किञ्चिदिव उच्यते। तत्र श्नु इत्यस्य उमङादेशस्य उदाहरणं भवति आप्नुवन्ति। तत्र आप् नु अन्ति इति स्थितिः भवति। नु इत्यत्र उकारः अस्ति खलु, तस्य स्थाने उवङादेशः भवति। आप्न उव् अन्ति, आप्नुवन्ति इति रूपं सिद्धं भवति। एवमेव राध्नुवन्ति, शक्नुवन्ति इत्यादीनि उदाहरणानि तत्र भवन्ति। सम्यक्। उकारान्तस्य धातोः उदाहरणं यथा चिक्षीयतुः, क्षि इति धातुः भवति, लिटः प्रसङ्गः, तत्र चिक्षि अतुस् इति स्थितिः भवति। चिक्षि अतुस् इत्यत्र क्षि इत्यत्र अन्ते इकारः अस्ति खलु, तस्य स्थाने इयङादेशः भवति। चिक्ष इय अतुस् मेलनेन चिक्षीयतुस् सस्य ऋत्वविसर्गे सति चिक्षीयतुः इति रूपं तत्र सिद्धं भवति। समीचीनम्। तत्र इकारान्तस्य उदाहरणं दृष्टम्। उकारान्तस्य धातोः उदाहरणं पश्यन्तु, शृण्वन्तु। लुलुवतुः अथवा लुलुवुः लिटः एव रूपं भवति। तत्र लुञ्छेदने इति धातुः भवति। लुलु अतुस् इति स्थितिः भवति। उकारस्य उवङादेशः भवति। लुल् उव अतुस्, लुलुवतुस् सस्य ऋत्वविसर्गे सति लुलुवतुः इति रूपं तत्र सिद्धं भवति। सम्यक्। भ्रू इति शब्दस्य तु भ्रूः द्विवचने भ्रुवौ भ्रुवः, तत्र भ्रू औ इति स्थितिः भवति। उकारस्य उमङादेशः भवति। भृ उव अतुस्, भृ उव औ, भ्रुवौ इति रूपं तत्र सिद्धं भवति। इति इमानि उदाहरणानि किञ्चित् परिचयार्थम् इव अत्र मया उक्तानि, परन्तु विशेषेण तु इमानि उदाहरणानि विस्तरेण च अस्माभिः अग्रिमेषु प्रकरणेषु तत्र नूनमेव पठिष्यन्ते। समीचीनम्। कथयति इति इयङि प्राप्ते इति व्याख्यातारं पश्यन्तु। कुमारी औ इत्यादौ इति शेषः इति द्विवचने। तर्हि इयं प्राप्तः, परन्तु इयं नापेक्षितः। यतः इयं स्यात् यदि अत्र ईकारस्य। अपि च इदमपि स्मरन्तु, युवोः इत्यत्र इ उ यु इत्युक्तं, तत्र तपरकरणं नास्ति। अतः तत्र विद्यमानेन इकारेण दीर्घ ईकारः अपि गृह्यते। अत एव कुमारी औ इत्यत्र दीर्घ ईकारस्यापि इयङादेशः प्राप्तः वर्तते। दीर्घ ऊकारस्य ओङादेशस्य च भ्रुवौ इति उदाहरणम् अधुनैव मया श्रावितं भवतां कृते। समीचीनम्। एवञ्च अग्रे कथयति कुमारी औ इत्यादौ इति शेषः। तर्हि कुमारी औ इत्यत्र इयङादेशः नापेक्षितः। यथा कुमार्यौ इति अन्विष्टं रूपं भविष्यति। द्वौ कुमार्यौ, परन्तु रूपं किमपेक्षितं? द्वौ कुमार्यौ, कुमार्यौ कुमार्यौ इत्यनयोः अस्ति भेदः। कुमार्यौ इत्येव स्यात्। अचिष्णुधातु भ्रुवाङ् योर्यङ् इत्यनेन सूत्रेण इयङादेशः न स्यात्। तदर्थं तत्र अग्रे अचिष्णुधातु भ्रुवाम् इति सूत्रस्यापि अपवादः अथवा इयङादेशस्य बाधकं सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते। तच्च सूत्रं भवति एवम्। एरनेकाचो संयोगपूर्वस्य इति। सम्यक्। तत्र एः इति एकं पदं भवति। एः इति पदं षष्ठ्यन्तं भवति। यथा
हरि इत्यस्य हरेः इति भवति खलु, तद्वद् इ इति ह्रस्व इ वर्णः यः वर्तते तस्य ह्रस्वेवर्णस्य अर्थात् ह्रस्वस्य इ वर्णस्य षष्ठीविभक्तेः एकवचने तत्र एः इति रूपं भवति। तत्र द्वितीयं पदं भवति अनेकाचः। षष्ठ्यन्तम् इदं पदं भवति। अनेकाच् इत्यस्य शब्दस्य षष्ठीविभक्तेः एकवचने इदम् अनेकाचः पदं भवति। असंयोगपूर्वस्य इत्यपि षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। तत्र एः इत्यस्य एव विशेषणद्वयं सूत्रे भवति। प्रथमम् अनेकाचः इति, द्वितीयम् असंयोगपूर्वस्य इति। एः कीदृशस्य एः? अनेकाचः एः। अपि च कीदृशस्य एः? असंयोगपूर्वस्य एः इत्युच्यते। समीचीनं। तर्हि तत्र अनेकाचः इत्यस्य विग्रहः द्रष्टव्यः। तत्र न एकम् अनेकम्, तत्र अथवा न एकः अनेकः, अनेकः अच् यस्मिन् सः अनेकाच्। कथं विग्रहः कर्तव्यः? न एकः अनेकः, अनेकः अच् यस्मिन् सः अनेकाच्, तस्य अनेकाचः। समीचीनम्। इदानीम् एः इत्यस्य इदं विशेषणं कथं सङ्गतिं भजते तत्सर्वं सूत्रार्थः यदा अस्माभिः श्रोष्यते, ज्ञास्यते, ततः परम् अस्माकं विस्तरेण स्फुटीकरणम् अथवा स्पष्टीकरणं तत्र भविष्यति। सद्यः भवतु, सद्यः विग्रहं पश्यन्तः भवन्तु। असंयोगपूर्वस्य इत्युच्यते। नास्ति संयोगः पूर्वः यस्य सः असंयोगपूर्वः, अथवा न विद्यते संयोगः पूर्वः यस्य सः असंयोगपूर्वः। बहुव्रीहि समासः भवति एवं किल। तस्य असंयोगपूर्वस्य, तत्र बहुव्रीहि समासः इत्युक्तमेव। इति अस्य पदस्य तत्र पदच्छेदः भवति। प्रकृते किं किम् अनुवर्तते तदस्ति कथयन् व्याख्यातारम् अधुना अनुसरामः। अपि च सर्वमपि प्रसङ्गं बुद्धौ संस्थापयन्तः पठामः। वयं तत्र कुमारी औ इत्यत्र इङादेशसम्प्राप्तिविषये, सम्प्राप्तेः निषेधविषये अथवा तस्याः सम्प्राप्तेः निवृत्त्यर्थं वयम् इदानीं पठन्तः स्मः। समीचीनं। कथयति इणो यण इत्यतः यणित्यनुवर्तते। इणो यण इत्यस्मात् सूत्रात् अष्टाध्याय्यां, तस्मात् यण इत्यस्य अनुवर्तनमत्र भवति। एरिति षष्ठ्यन्तं तदुक्तमेव। इवर्णस्य इत्यर्थः। एः इत्यस्य कोऽर्थः? इवर्णस्य। कथयति पूर्वसूत्रे श्नुधातु भ्रुवाम् इति द्वन्द्वनिर्देशे अपि धातोः इति पृथक्कृतस्य षष्ठ्यन्तम् अनुवर्तते खलु। तत्र धातुः इति पदं पदस्य मध्ये वर्तते। श्नुधातु भ्रुवाम् इति यत् समस्तपदं वर्तते तस्य समस्तपदस्य मध्ये वर्तते। अतः तस्य एकदेशभूतः अयं धातुः इति अत्र अनुवर्तते। षष्ठ्यन्ततया धातोः इत्येवं षष्ठ्यन्ततया तस्य अत्र अनुवर्तनं भवति। क्वचित् एकदेशोऽप्यनुवर्तते इति परिभाषा अपि वर्तते। कथयति न तु श्नुभ्रुवावपि, नाम श्नुधातु भ्रुवाम् इत्यस्मात् श्नु अपि च भ्रू इत्यनयोः तु अनुवर्तनं
तत्र न भवति। एवं किल। ततः कथयति तत्र इवर्णाभावात्, नाम कुतः तयोः अनुवर्तनं न भवति? यतः अश्नु इति इकारान्ततान् न भजते, किञ्च भ्रू इत्यपि इकारान्ततान् न भजते। असम्भवः अस्ति तत्र इकारान्ततायाः। एवं खलु कथयति धातोः इत्यनुवृत्तं चावर्तते, अर्थात् धातोः इति अनुवृत्त्या यल्लब्धं तत् आवर्तते, तस्य आवर्तनं भवति इति भावः। सम्यक्। ततः उच्यते एकम् अवयवषष्ठ्यन्तं, नाम धातोः यथा अर्थवदग्रहणे इति सूत्रे प्रत्यये इत्यस्य आवर्तनं कृतं खलु, अर्थात् द्विः, तस्य तत्र सत्ता स्वीकृता, विद्यमानता, सत्ता अर्थात् विद्यमानता स्वीकृता। तद्वत् प्रकृते अपि धातोः इत्यस्य आवर्तनं विधाय तस्य तत्र प्राप्तद्वित्वस्य सत्ता स्वीक्रियते, नाम धातोः इति। तत्सर्वं व्याख्यानाश्रितं, व्याख्यानञ्च लक्ष्याश्रितं। सम्यक्। लक्ष्यं नाम उदाहरणं, प्रयोगः। कथयति एकं षष्ठ्यन्तं, नैव एकम् अवयवषष्ठ्यन्तम्, अर्थात् धातोः इति यद्विः कृतं तत्र एकं यद् वर्तते धातोः तद् अवयवषष्ठ्यन्तं वर्तते। सम्यक्। अन्यत् स्थानषष्ठ्यन्तम्, अन्यत् तु स्थानषष्ठ्यन्तं वर्तते। यथा सूत्रार्थे पश्यन्तु आरम्भादेव धात्ववयव इति, तदा षष्ठ्यन्तं यदा एकं धातोः इति पदं स्वीकृतं तदा अयमर्थः लब्धः। एवं किल। तदनन्तरम् इवर्णस्तदन्तो यः धातुः, मूले सूत्रार्थे पश्यन्तु, धातुः तदन्तस्य अनेकाचः इति एतादृशः च अर्थः तत्र स्थानषष्ठ्या लब्धः। तत् समग्रं सूत्रार्थश्रवणं यदा वयं करिष्यामः तदा ज्ञातं भविष्यति। अग्रे कथयति एरिति च धातोरिति षष्ठ्यन्तस्य विशेषणं, नाम प्रकृतसूत्रे, अस्मिन् सूत्रे एः इति यद्वर्तते तद् एः इति धातोः षष्ठ्यन्तस्य, नाम षष्ठ्यन्तस्य यद् धातोः इति वर्तते तस्य विशेषणं भवति इति भावः। अग्रे कथयति तदन्तविधिः, अतः प्रकृते तदन्तविधिर्जायते इति। ततः कथयति इवर्णान्तधातोरित्यर्थः, नाम कीदृशः धातुः, यः धातुः इवर्णान्तः भवति तस्य इवर्णान्तस्य धातोः इति। अग्रे कथयति अवयवषष्ठ्यन्तकृतधातोः इत्येतद् असंयोगपूर्वस्य इत्यत्र संयोगांशे अन्वेति इत्यपि स्मर्तव्यं। नाम द्वितीयः धातोः यः वर्तते तस्य सम्बन्धः अथवा अन्वयः कस्मिन् तद्विषये कथयन् अस्ति। अवयवषष्ठ्यन्तकृतधातोः इत्येतद्, नाम अवयवषष्ठ्यन्तं यत् अस्माभिः अत्र स्वीकृतम्, एवं किल, तत्पदम् असंयोगपूर्वस्य इत्यत्र, नाम सूत्रे असंयोगपूर्वस्य इत्यत्र वर्तते खलु, तत्रापि संयोगांशः अर्थात् संयोगविषयः, संयोगशब्दः यः वर्तते, एवं खलु। संयोगांशे अन्वेति, तत्रैव तस्य अन्वयः वर्तते, नाम सम्बन्धः वर्तते। एतत् सर्वमपि कथं सूत्रार्थः लप्स्यते तत् सा समग्रापि युक्तिः अत्र बोध्यमाना वर्तते, तावदेव। सम्यक्। अग्रे कथयति धात्ववयवसंयोगपूर्वः यस्मात् सः धात्ववयवसंयोगपूर्वः। सम्यक्। असंयोगपूर्वः इत्यस्य विग्रहं कथयन् अस्ति। अस्माभिः पूर्वं सामान्यतया उक्तं, व्याख्याता अधुना कथयन् अस्ति किं, धात्ववयवसंयोगपूर्वः यस्मात् सः धात्ववयवसंयोगपूर्वः तद्भिन्नः असंयोगपूर्वः तस्य असंयोगपूर्वस्य इति भावः। इवर्णविशेषणं, नाम सूत्रे एः इत्यस्य इदं विशेषणं भवति इति भावः। सम्यक्। अस्य सूत्रस्य अर्थः
अग्रिमपाठे अस्माभिः पूर्णतया पठिष्यते। अधुना तावत् अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य 570तमः पाठः अथवा 570तः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।